ओम सर्वेभ्यः श्रोतृभ्यः नमः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतपाठे अस्माभिः यद्यत् पठितं तदेकवारं स्मरामः। बहुव्रीहिसमासप्रकरणे वयं स्मः। तस्य सप्तविंशः पाठः अद्य आरभ्यते। इतः पूर्वम् अस्माभिः षड्विंशतिः पाठाः पठिताः वर्तन्ते। एकस्याः घण्टायाः एकः पाठः अस्माकं भवति इति वयं जानीमः। गतपाठे अस्माभिः ऐनासिकायाः संज्ञायां न सञ्जास्थूलात् इति सूत्रस्य अवशिष्टः विचारः कृतः। अपि च पूर्वपदात् संज्ञायामगः इति सूत्रस्यापि विचारः दृष्टः। विस्तरेण तत्र अस्माभिः चिन्तनं कृतम्। रघुनाथ इत्यादि प्रयोगानां तत्र णत्व विषयकः विचारः अपि कृतः। ततः परं वार्तिकं खुरखराभ्यां वा नस् इति पठितम्। तस्य च खुरणाः खरणाः इति उदाहरणद्वयं ज्ञातम्। प्रकृते भाष्ये अनुक्तः विकल्पः दीक्षितेन यः अत्र कृतः वर्तते वार्तिके, तस्य अनुक्तस्य विकल्पस्य विषये अपि अस्माभिः चर्चा कृता गतपाठे। भवतु, इदानीं वयं अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति तत्र साक्षात् ऐनासिकायाः संज्ञायां न सञ्चास्थूलात् इति सूत्रानन्तरमेव अष्टाध्याय्याम् इदं सूत्रं भवति। क्रमेण बहुव्रीहि समासे समासान्त विधायकानि सूत्राणि, समासान्त प्रत्यय विधायकानि सूत्राणि इदानीं अस्मिन् समये प्रकरणान्ते अत्र उच्यमानानि सन्ति। अन्येपि विषयाः प्रकरणसम्बद्धाः अग्रे वक्ष्यन्ते। एवं तर्हि सूत्रं भवति अग्रिमम् उपसर्गाच्च इति। उपसर्गाच्च इत्यस्मिन् सूत्रे द्वे पदे स्तः। उपसर्गात् इति एकं, च इति अपरम्। उपसर्गात् इति पञ्चमी विभक्तेः एकवचनं भवति, च इति अव्ययपदं भवति। तत्र ऐनासिकायाः न सञ्चास्थूलात् इति सर्वमपि सूत्रम् अनुवर्तते। बहुव्रीहौ समासान्ताः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यादि सर्वं लभ्यते। अतः तत्र सूत्रार्थः क्रियते। किमुच्यते? प्रादेर्यो नासिका शब्दः तदन्तात् बहुव्रीहेः अच् इति प्रत्ययः भवति। अपि च किम् उक्तवान्? नासिकायाः नसादेशश्च इति। अयं सूत्रार्थः वर्तते। उपसर्गाः नाम के? प्रादयः। क्रियायोगे उपसर्गत्वं प्राप्नुवन्ति, जानीमः वयम्। अतः ते प्रादयः ये सन्ति तेभ्यः प्रादेः, तत्र पञ्चमी अस्ति, पञ्चम्यन्ततया एव तत्र अर्थः स्वीकृतः, प्रादेः इति। तर्हि तेभ्यः प्रादिभ्यः अथवा प्रादेः नाम प्रा आदि येषां तेभ्यः, तस्मात् एकवचनेन अत्र उक्तं वर्तते। प्रादिग्रहण तत्र ग्रहणेन सर्वेषामपि प्रादिनां ग्रहणं तत्र भवितुम् अर्हति, एवं खलु? एवं तर्हि तत्र
प्रादिषु विद्यमानात् कस्माच्चित् परे नासिका शब्दः यदि भवति बहुव्रीहि च तत्र समासः अपेक्षितः तादृशात् बहुव्रीहेः अच् इति प्रत्ययः भवति नासिका शब्दस्य नस् इति आदेशः भवति इति। उन्नसः इत्यादयः प्रयोगाः अस्माभिः साधयिष्यन्ते। प्रकृते उन्नसः इति प्रयोगः साधनीयः अस्माभिः वर्तते। तत्र इदं कार्यं तु गतसूत्रेणपि साधयितुं शक्यते खलु। किं नूतनं कार्यम् अत्र कृतम् इति चेत् तत् कथयति। किम् ननु कः व्याख्याता कथयन्नस्ति ननु ऐनासिकायाः इत्येव सिद्धे नाम ऐनासिकायाः संज्ञायां न सञ्चा स्थूलात् इत्यनेन सूत्रेण एव सिद्धे किमर्थम् इदम् इत्यत आह नाम इदं सूत्रं कुतः आरब्धव्यम् इति चेत् आह कथयति मूले एव उक्तं किम् असंज्ञार्थमिदम् सत्यं कार्याणि तानि एव सन्ति परन्तु तत्र कस्मिन् कस्मिन् स्थाने एभिः कार्यैः भाव्यम् तत्र उक्तम्। पूर्वं तु संज्ञायामेव गम्यमानायाम् इत्युक्तम् परन्तु प्रादिनां यदि समासस्तत्र कर्तव्यः न प्रादिभ्यः परः यदि नासिका शब्दः भवति तस्मात् अपि तत्र नासिकान्तात् शब्दात् अच् प्रत्ययः अपि च नासिका इति शब्दस्य स्थाने नस् इति आदेशः भवितुम् अर्हति। तत् सत्यम्। परन्तु अयं विषयः न संज्ञायाम् असंज्ञायाम् अयं विषयः प्रवर्तते। अतः असंज्ञार्थम् इदं वचनम् आरब्धम्। कार्यं समानम् अस्ति परन्तु वचनस्य प्रयोजनम् असंज्ञार्थं वर्तते इत्यर्थः। एवं खलु। तर्हि तत्र उदाह्रियते। किम् उदाह्रियते? उन्नता नासिका यस्य सः उन्नसः इति। उन्नता नासिका यस्य इति लौकिकविग्रहः। उद् सु नासिका सु इति अलौकिकविग्रहः। अनेकमन्यपदार्थे इत्यनेन समासः प्रातिपदिकसंज्ञा सुबुलुक्। उद् नासिका इति आयाति। उद् इति विशेषणत्वात् पूर्वपदं भजते। सप्तमी विशेषणे बहुव्रीहौ इति अग्रे पठिष्यते पूर्वनिपातव्यवस्था। परन्तु तद्विषये पूर्वं मया उक्तं वर्तते, सामान्येन उक्तं वर्तते तद्विषये। एवं तर्हि उद् नासिका समासान्तः अच् प्रत्ययः। उद् नासिका अ नासिका इत्यस्य च नस् इति आदेशः। उद् नस् अ तत्र यरोनासिकेन नासिको वा इत्यनेन दकारस्य नकारः। उन् नस् अ उन्नस सु सस्य ऋत्वविसर्गे उन्नसः इति प्रयोगः सिद्ध्यति इत्यर्थः। एवं किल। अतः उन्नसः इति प्रयोगः सिद्धः भवति। तत्र अन्यानि अपि उदाहरणानि अन्यदपि उदाहरणं भवितुम् अर्हति। प्रणसः इति। प्रगता नासिका यस्य सः प्रणसः अथवा प्रकृष्टा नासिका यस्य सः प्रणसः कञ्चन अर्थविशेषमादाय तत्र बहुव्रीहि समासः कर्तुं शक्यते। अन्येपि प्रादयः गृहीतुं शक्यन्ते। तत्र प्र इत्येव एक एव प्रादिः ग्राह्यः इति नास्ति। प्रकृते तु सामान्येन तत्र एकमेव तत्र उदाहरणं प्रदत्तम्। उद् इति उपसर्गम् आदाय प्र इति उपसर्गम् आदाय अपि प्र इति प्रादिम् आदाय अपि उदाहरणानि भवितुम् अर्हन्ति इत्यर्थः। प्रकृते उद् इति प्रादिः गृहीतः भवतु। अपि च उन्नतार्थे प्रकृते उद् इति प्रादिः प्रयुक्तः वर्तते। एवमेव अन्येषु भिन्नेषु भिन्नेषु अर्थेषु तान् तान् प्रादीन् स्वीकृत्य वयम् अत्र समासं कर्तुं शक्नुमः इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। इदानीं वयम् अग्रिमं सूत्रं द्रक्ष्यामः। अग्रिमं सूत्रं वर्तते तत्र णत्व
विधायकं वर्तते। णत्व विधान विषये अग्रिमेण सूत्रेण व्यवस्था कथयिष्यते। सूत्रं वर्तते उपसर्गा कथं वर्तते उपसर्गादनोत्परः इत्यस्ति खलु। अष्टमाध्यायस्य चतुर्थे पादे णत्वप्रकरणं भवति इति वयं जानीमः। तत्रैव 28 इदं सूत्रं वर्तते। सूत्रस्य पदच्छेदः द्रष्टव्यः। उपसर्गात् इति पंचमी विभक्तेः एकवचनं भवति। अनोत्परः इति तत्र प्रथमा विभक्तेः एकवचनं भवति किल। तत्र अनोत्परः इत्यत्र अस्माभिः विग्रहः ज्ञातव्यः। कथं विग्रहः तस्य पदस्य इति चेत् ओकारात् परः ओत्परः पंचमी तत्पुरुषः तत्र वर्तते। ओकारात् परः ओत्परः न ओत्परः अनोत्परः न तत्पुरुषसमासः वर्तते खलु। तत्र ओत् इति तपरकरणं कृतं वर्तते। अतः ओकारात् परः नाम ओ इति वर्णात् परः यः भवति सः भवति ओत्परः। यः ओत् वर्णात् परः न भवति अर्थात् न ओत्परः सः अनोत्परः इति न तत्पुरुषसमासः अत्र भवति। तत्र अष्टाध्याय्यां तावत् इतः पूर्वं पठितात् सूत्रात् नस् इति अनुवर्तते। इतः पूर्वम् अष्टाध्याय्यां सूत्रं भवति नश्च धातुस्थो ऋषुभ्यः इति। तत्र गतसूत्रे नश्च इति तत्र नस् इति अस्ति। नस् इति तस्य अनुवर्तनं प्रकृते भवति। अतः कथयति किं कथयति व्याख्यातारं पश्यन्तु। तत्र अयन्तु कः ग्रन्थकारः दीक्षितस्तु भाष्ये उक्तं सिद्धान्तं पुरस्कृत्य एव सूत्रार्थं वक्ष्यति। वयं भाष्ये उक्तं सिद्धान्तं सद्यः परित्यज्य ततः पूर्वं सूत्रकारेण यथा सूत्रं कृतं वर्तते तदनुसारं सूत्रार्थम् आदौ अवगच्छामः। नाम सूत्रं वास्तविकं यद् वर्तते तस्य सूत्रस्य प्रवृत्तिम् अर्थं च आदौ अवगच्छामः। ततः परं तर्हि सूत्रकार नाम मूलसूत्रं यद् वर्तते वयं तद् मूलसूत्रम् आदौ आदाय तत्र तस्य अर्थं तस्य उदाहरणं च द्रक्ष्यामः। एवं खलु। उपसर्गादनोत्परः इत्येव व्याख्यातापि तथैव कुर्वन् वर्तते। सः आदौ उपसर्गादनोत्परः इति यद् मूलसूत्रम् अस्ति सूत्रस्य मूलस्वरूपं यद् वर्तते नाम सूत्रकारेण पाणिना यथा सूत्रमुक्तं वर्तते तदनुसारम् आदौ व्याख्यास्यति तस्य उदाहरणानि च वक्ष्यति प्रत्युदाहरणानि अपि वक्ष्यति। ततः परं भाष्यसिद्धान्तम् आदाय दीक्षितेन यथा सूत्रार्थः कृतः वर्तते भाष्यस्य विचारमादाय वयं तं सूत्रार्थमपि पश्चात् द्रक्ष्यामः। एवञ्च कथयति किं कथयति व्याख्यानं पश्यन्तु। तत्र उपसर्गादनोत्पर इति सूत्रमिति इति उक्तवान् किम् उपसर्गादनोत्परः इति सूत्रं मूले पश्यन्तु उपसर्गादनोत्परः इति सूत्रम् एतावदेव उक्तं वर्तते। अतः एतस्य एव आदौ व्याख्यानं करिष्यते। मूले इति सूत्रम् इत्यतः अग्रे यदुक्तं किं तद्भङ्क्त्वा भाष्यकारः आह तद्वयं पश्चात् पश्यामः। अतः उपसर्गादनोत्परः इति सूत्रम् अत्रैव वयं सद्यः विचारं करिष्यामः। कथयति तत्र हि
तत्र नाम क्व उपसर्गादनोत्परः इति वर्तते यत् सूत्रम् तत्र तत्र हि नश्च धातुस्थो ऋषुभ्यः इति मया अधुनैव यत् सूत्रम् उक्तं ततः इति सूत्रान् नसिति लुप्तषष्ठीकम् अनुवर्तते नाम नश्च धातुस्थो ऋषुभ्यः इत्यस्मात् सूत्रात् नस् इति यद्वर्तते तद् तत्र षष्ठी विभक्तिः भवति परन्तु षष्ठ्याः तत्र लोपः करिष्यते तत्सूत्रं यदा यत्र आगमिष्यति वयं तत्रैव द्रक्ष्यामः परन्तु ततः नस् इति अनुवर्तते इत्यर्थः पुनश्च रसाभ्यां नोणः समानपदे इत्यस्मात् रसाभ्यां नोणः इति अनुवर्तते समीचीनम् एवञ्च अनुवर्तनद्वयम् आदाय सूत्रार्थः द्रष्टव्यः नाम उपसर्गादनोत्परः इति केवलं यत् सूत्रं वर्तते तस्य अर्थः एतद् अनुवृत्तिद्वयमादाय कः उपपन्नः भवति चेत् तम अर्थं कथयति अपि च सद्यः वयं पुनः वदन्नस्मि सद्यः वयम् अष्टाध्याय्यां यत् पठितं सूत्रं वर्तते तत् सूत्रमादाय एव चिन्तनं कुर्वन्तः स्मः भाष्यस्य सिद्धान्तपूर्वकं सूत्रस्य चिन्तनं सद्यः इतोपि अस्माभिः नारब्धं वर्तते एवं किल एवं तर्हि तत्र कः सूत्रार्थः भवति चेत् कथयति उपसर्गस्थात् रेफषकारात् परस्य नाम निमित्तभूतः यः वर्तते वर्णः रेफः अपि च अपरः वर्णः यः षकारः सः यदि उपसर्गे भवति उपसर्गे तिष्ठेत यदि उपसर्गस्थः यदि सः रेफः अथवा षकारः भवति षकारात् परस्य नसः नस्यणः स्यात् नाम नस् इति यद् वर्तते तस्य नकारस्य णकारः भवति इत्यर्थः अपि च एतावता समग्रः सूत्रार्थः न समाप्तः अनोत्परः इत्यपि उक्तं खलु तत्र कथयति ओत्परस्तु नकारः णत्वं न प्राप्नोति इत्यर्थः यदि उपसर्गात् परः यदि नसः सः नकारः ओत्परे यदि भवति नाम ओकारात् परे यदि भवति तर्हि तादृशस्य नकारस्य णत्वं न भवति सः नकारः णत्वं न प्राप्नोति तादृशः नकारः क्व लभ्यते यः ओकारात् परः भवति तत्तु वयं पठिष्यामः उदाहरणेषु प्रत्युदाहरणे चिन्तनं तस्य करिष्यते एवं खलु इति सूत्रार्थः एतत् सूत्रार्थं सम्यक् बुद्धौ स्थापयन्तु अग्रे कथयति अखण्डपदस्थत्वात् अप्राप्तौ इदं सूत्रम् न किमुक्तम् अखण्ड न खण्ड इति खण्डपदस्थत्वात् अप्राप्तौ इदं सूत्रम् नाम खण्डपदे एव नाम असमानपदे एषा व्यवस्था उच्यमाना वर्तते असमानपदे च णत्वं रसाभ्यां नोणः समानपदे इत्यनेन न सम्भवति न च अट्कुव्वाङ्नुं व्यवायेऽपि इत्यनेन सम्भवति एताभ्यां द्वाभ्यामपि सूत्राभ्यां तत्र असमानपदे णत्वं न सम्भवति समानपदमेव अपेक्षितं यथा रामेण यथा च रामाणाम् इत्यादि एवं किल अतः खण्डपदस्थत्वात् नाम प्रकृते खण्डपद नाम खण्डखण्डशः पदानि यत्र भवन्ति तानि क्व भवन्ति समासे भवन्ति अतः प्रकृते अप्राप्तौ नाम णत्वविधानेन इतः पूर्वम् उक्तेन णत्वविधानेन प्रकृते णत्वं न प्राप्यमाणं वर्तते अतः इदं सूत्रम् इदं णत्वविधानं सूत्रकारेण आरब्धं वर्तते उपसर्गादनोत्परः इति उदाहरति किम् प्रण आयुंशितारिषत् इत्युदाहरणम् इदमुदाहरणं वर्तते अत्र पश्यन्तु प्र इति उपसर्गः भवति तस्मिन् उपसर्गे निमित्तं वर्तते रेफः तस्मात् परे न इति अस्ति तस्य न इत्यस्य नकारस्य णत्वं भवति प्रण आयुंशितारिषत् इति तु उदाहरणं भवति सूत्रस्य एवं किल परन्तु प्रत्युदाहरणमपि द्रष्टव्यं नाम तत्र निषेधः यः उक्तः तद् निषेधविषये अपि चर्चा कर्तव्या अतः कथयति अग्रे किम् अनोत्परः किम् नाम तत्र
सः नकारः ओत्परः न स्यात्। पूर्वं कः अर्थः कृतः? ओत्परस्तु नकारः णत्वं न प्राप्नोति इत्यर्थः। एकं परिष्कारम् अत्र कर्तुम् इच्छामि। मया तत्र ओत्परस्तु नकारः इति यदुक्तं तस्य व्याख्यानं मया सरलीकृत्य भवतां कृते किम् उक्तमासीत् नाम एषः नकारः ओकारात् परः न स्यात् इति अर्थः नास्ति तत्र, परन्तु ओत्परः अयं नकारः नाम अस्मात् नकारात् परे ओत् न स्यात् नाम ओकारः न स्यात् इत्यर्थः। पश्यन्तु, ओत् परः यस्मात् सः ओत्परः। अतः अयं नकारः ओकारात् परे न भवतु इति न, परन्तु अस्मात् नकारात् परे ओ न भवतु इति अर्थं बुद्धौ स्थापयन्तु। कस्य? अनोत्परः। अतः एव तस्य अस्माभिः व्याख्यानमपि एवमेव कृतमासीत् किल? ओकारात् परः ओत्परः, न ओत्परः, अनोत्परः। नाम यत्र एषः यत्र अस्मात् नकारात् परे ओ इति भविष्यति तत्र उपसर्गस्थान् निमित्तात् तत्र नकारस्य ण इति आदेशः न भविष्यति। एवं रीत्या तत्र व्यवस्था ज्ञातव्या। इदानीं प्रकृते पश्यन्तु, उदाहरणम् अस्ति। किम्? अनोत्परः किम् इत्यत्र कथयति। प्रणो मुञ्चतम् इति प्रकृते उदाहरणं पश्यन्तु भवन्तः। प्रकृते प्र इत्यस्मात् परः यः वर्तते नस्, यः नो इति रूपेण श्रूयमाणः वर्तते। गत उदाहरणे किम् उदाहरणं दृष्टं? प्रण आयुंषि। तत्रापि प्र इत्यस्मात् परः अस्ति नस्, तत्र सन्धिवशात् विसर्गः न श्रूयमाणः वर्तते। अयमेव भेदः वर्तते। प्रकृते सन्धिवशात् ओत्वं जातं वर्तते। अतः प्रणो मुञ्चतम्। प्रणो मुञ्चतम् इत्यत्र नकारात् परे ओकारः श्रूयमाणः वर्तते। अतः अयं न यः वर्तते प्रणो मुञ्चतम् इत्युदाहरणे यः न इति वर्णः वर्तते सः न वर्णः ओत्परः वर्तते। नाम ओत्परः यस्मात्, ओ इति वर्णः परः यस्मात् ओत्परः वर्तते इति कृत्वा सूत्रे कृतेन अनोत्परः इति निषेधेन अत्र नो इत्यत्र नकारस्य णत्वं न भवति। अतः प्रणो मुञ्चतम् इत्येव उच्यते, न तु प्रणो मुञ्चतम् इति। ज्ञायते किल? अतः अनोत्परः इति पदस्य प्रयोजनम् इदं वर्तते। यदि तु सूत्रे अनोत्परः इति नोच्येत तर्हि प्रणो मुञ्चतम् इति अपेक्षिते उदाहरणे अपि प्रणो मुञ्चतम् इति णत्वस्य प्राप्त्या अनिष्टप्रयोगः स्यात्। यस्तु नापेक्षितः प्रयोगः कः अपेक्षितः? प्रणो मुञ्चतम् इत्यत्रैव इत्येव प्रयोगः अपेक्षितः। कथयति अत्र तदेव तमेव विषयं कथयति। अत्र ओतपरकत्वान्नणत्वम् इति स्थितिः। एवं खलु? नाम प्रकृते ओतपरकत्वं वर्तते नकारस्य इति कृत्वा णत्वं न भवति इति इत्यर्थः। एवं खलु? इति एतावता अस्माकं परिज्ञानाय प्रकृतसूत्रे क्रियमाणस्य करिष्यमाणस्य च विचारस्य समग्रतया सरलतया संपूर्णतया अवगमाय च सूत्रं तस्य अर्थं तस्य च प्रत्युदाहरणं च पुरस्कृत्य विचारणं कृतवान् व्याख्याता। अतः इदानीम् अग्रे कः विचारः प्रचलति, अत्र कः सैद्धान्तिकः पक्षः प्रकृते प्रचलति, तद्विषये अस्माकम् इतोपि सूक्ष्मतया स्पष्टता भविष्यति। समीचीनं भवतु। अग्रे कः विचारः? इदानीं वयम् अग्रे तं विचारं प्रविशामः। किं कथयति व्याख्याता? तद्भङ्क्त्वेति। मूले पश्यन्तु। तद्भङ्क्त्वा भाष्यकार आह। नाम एतस्य सूत्रस्य भङ्गं कृत्वा, नाम एतत् सूत्रम् एवं न वक्तव्यम्, एवं सूत्रं कथं वक्तव्यं तद् अग्रे वदिष्यति। उपसर्गात् बहुलम् इत्येवं वक्तव्यं। किमर्थं वक्तव्यं तत्तु सर्वं प्रतिपादयिष्यते इदानीम् अस्माभिः। तद्भङ्क्त्वा नाम उपसर्गादनोत्परः इति सूत्रं यत् सूत्रकारेण कृतं वर्तते तथा न वक्तव्यं, तथा सूत्रं न कर्तव्यं। सूत्रं तु एवं कर्तव्यम्।
अतः कथयति अस्य तत्र तद्भङ्क्त्वा इत्यस्य समन्वयनं करोति व्याख्याता। किं कथयति? अनोत्परः इत्यपनीय तत्स्थाने बहुलम् इति च कृत्वा भाष्यकारः आह इत्यर्थः। नाम भाष्यकारेण अस्मिन् सूत्रे अनोत्परः इति पदम् अपसारितः, तस्य स्थाने बहुलम् इति योजितम्। अतः उपसर्गात् बहुलम् इति सूत्रं कृतम्। तथा च फलितं सूत्रमाह। किम् आह? उपसर्गात् बहुलम्। उपसर्गात् बहुलम् इति सूत्रं कर्तव्यम् इति महाभाष्यकारः पतञ्जलिः कथयति इत्यर्थः। अस्तु, महाभाष्यकारः एवं रीत्या कुतः कथयति? तत्र अस्ति कश्चन विचारः। सः विचारः इदानीम् अग्रे कर्तव्यः अस्ति। कथयति निमित्तादिति आदौ सूत्रार्थः कथयति। उपसर्गात् बहुलम् इति भाष्यकाररीत्या कः सूत्रार्थः भवति तद् कथयति। किं कथयति? उपसर्गस्थात् निमित्तात् परस्य नसः नस्य णः स्याद् बहुलम्। बहुलस्य च अर्थः अस्माभिः ज्ञायते एव। क्वचित् प्रवृत्तिः, क्वचिदप्रवृत्तिः, क्वचित् विभाषा, क्वचिदन्यदेव इत्यादि। अतः अत्रापि उपसर्गात् बहुलम् इत्यत्र बहुलग्रहणसामर्थ्यात् प्रकृते अपि क्वचित् प्रवृत्तिः भविष्यति, क्वचित् प्रवृत्तिः न भविष्यति णत्वस्य इति भवतु नाम। तर्हि भाष्यकाररीत्या कृतस्य सूत्रस्यापि अर्थः अस्माभिः तावत् स्फुटीकृतः। कथयति अग्रे निमित्तादिति नाम रेफशकारान्मकादित्यर्थः। रेफशकारात्मकात् इति वक्तव्यं वा इति भाति। व्याख्यायाः पंक्तिम् अवधानेन पश्यन्तु। निमित्तादिति अग्रे किम् उक्तवान्? रेफशकारान्मकादित्यर्थः। रेफशकारात्मकात् इति वक्तव्यमासीत् इति मम भाति। रेफशकारात्मकात् इति तत्र न स्थाने वयं तकारं लिखेम इति मे भाति। पाठभेदः तु द्रष्टव्यः। रेफशकारान्मकादित्यर्थः न युज्यते खलु। रेफशकारान्मकादिति कथं वदति अथवा कः अर्थः अस्य? एकक्षणं पाठभेदं पश्यन्नस्मि। तद्भङ्क्त्वा भाष्यकाराः पाठभेदः सम्यक् लब्धः। रेफशकारात्मकात् तत्र तकारं कुर्वन्तु। नाम एतद् तदेव रामलाल कपूर् ट्रस्ट मोतीलाल बनारसीदास तः यत् प्रकाशनं कृतं वर्तते तत्र अयं दोषः वर्तते। तथा रेफशकारात्मकात् इति कुर्वन्तु। आत्मन् शब्दे मकारे परतः सूत्रान्तकारस्य नकारः न भवति, तकारः तथैव तिष्ठति। भवतु नाम। अस्तु, किं कथयति अग्रे? उपसर्गादनोत्परः इति यथा श्रुते तु नाम उपसर्गादनोत्परः इति यथा सूत्रं कृतं वर्तते सूत्रकारेण तथा तु नाम यथा श्रूयते सूत्रं तद्वदेव तत् सूत्रं यदि अङ्गीकुर्मः, उपसर्गात् बहुलम् इति सूत्रं यदि न कुर्मः तर्हि किं स्यात् तत् कथयति। यथा श्रुते तु प्रणोनयः इत्यादौ अव्याप्तिः एवं खलु। तत्र प्रणोनयः इत्यत्र तत्र णत्वं न स्यात्। किं कथयति? इत्यादौ अव्याप्तिः। इत्यादौ सूत्रस्य प्राप्तिरेव न स्यात्। कथं? पश्यन्तु, अवधानेन पश्यन्तु। प्रणो प्र उपसर्गात् पूर्वकं प्र उपसर्गात् परः नस् अस्ति, यः नो इति रूपेण श्रूयते, परन्तु तत्र णत्वम् अपेक्षितम्। एवं किल? णत्वम् अपेक्षितम्, परन्तु सूत्रे तु निषेधः खलु कृतः वर्तते। किमुक्तम्? अनोत्परः नाम प्र उपसर्गात् परः यः नस् अथवा यः नकारः सः नकारः नाम नसः यः नकारः सः ओत्परः न अपेक्षितः। प्रकृते तु नसः नकारात् परे ओकारः अस्ति खलु। अस्ति तर्हि उपसर्गादनोत्परः इत्यनेन सूत्रेण सुतराम् अत्र णत्वं भवितुं नार्हति, यथा अस्माभिः पूर्वं प्रणो मुञ्चतम् इति साधितम्। अतः प्रकृतेऽपि णत्वं न स्यात्।
णत्वं न स्यात् तर्हि श्रूयमाणः अभीष्टः प्रयोगः प्रणोनयः इति न सिद्ध्येत्, नाम णत्वं न सिद्ध्येत्। अतः अव्याप्ति, अयम् अव्याप्तिदोषः जातः। लक्ष्ये लक्षणस्य अघटकत्वं, नाम यदि लक्ष्ये लक्षणं न प्रवर्तते तर्हि सः दोषः अव्याप्त्याख्यः दोषः इत्युच्यते। अतः अव्याप्तिः जायते। तर्हि प्रणोनय इति सूत्रं न सिद्ध्यति। अग्रे कथयति, इदानीम् अतिव्याप्तिदोषमपि विचारयति। प्रणः पूषा इत्यादौ अतिव्याप्तिश्चेतीति भावः। प्रणः पूषा इति कश्चन तत्र प्रयोगः, तत्र णत्वं नापेक्षितं, तत्र णत्वरहितः एव प्रयोगः अपेक्षितः, प्रणः पूषा इति। परन्तु उपसर्गादनोत्परः इति यदि सूच्येत तर्हि प्रकृते अपि यत्र अपेक्षा नास्ति णत्वस्य तत्रापि णत्वस्य प्राप्त्या तत्र अतिव्याप्तिदोषः उपस्थितः भवति। अतः प्रणोनय इत्यत्र अव्याप्तिदोषः उपतिष्ठते, प्रणः पूषा इत्यत्र अतिव्याप्तिदोषः उपतिष्ठते। यदि वयम् उपसर्गादनोत्परः इत्यतावदेव सूत्रं कुर्याम तर्हि, यदि तो तत्र उपसर्गात् बहुलम् इति सूत्रं कृतं तर्हि क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः, क्वचिद् विभाषा क्वचिदन्यदेव। तर्हि यत्र तर्हि प्रणोनय इत्यत्र णत्वस्य प्रवृत्तिः भविष्यति, क्वचित् प्रवृत्तिः भविष्यति। प्रणः पूषा इति क्वचित् अप्रवृत्तिरेव भविष्यति। अतः उपसर्गात् बहुलम् इति सूत्रिते तु तत्र अव्याप्तिदोषः अपि वारितः भवति, अतिव्याप्तिदोषोऽपि वारितः भवति बहुलग्रहणसामर्थ्यादित्यर्थः। एवं खलु। एवञ्च उपसर्गात् बहुलम् इत्यस्य प्रयोजनं बोधयित्वा ततः परं मूले उक्तम् उदाहरणं साधयति। किं? प्राणसः कथं विग्रहः इति चेत् कथयति, प्रगता नासिका यस्य इति विग्रहः। तत्र इति लौकिकविग्रहः, अलौकिकविग्रहः प्रसु नासिकासु समासः प्रातिपदिकसंज्ञा सुब्लुक् खलु। नासिका प्रगता इत्यस्मिन् अर्थे तत्र प्र इति प्रयुक्तः वर्तते, परन्तु समासः प्रकृते अनेकमन्यपदार्थे इत्यनेन न वक्तव्यः। वार्तिकं पठितमासीत् अस्माभिः एकं, नाम तस्यैव अनुवादपरकं वार्तिकं। यद्यपि समासः तेनैव वार्तिकेन तु तत्र उत्तरपदलोपः क्रियते। प्रादिभ्यो धातुजस्य वाच्यो वाचोत्तरपदलोपः, तेन प्रकृते समासः वक्तव्यः। अपि च गता इति उत्तरपदस्य लोपोऽपि वक्तव्यः। बहुव्रीहि समासः। अस्तु, किमवशिष्टं? प्रानासिका इत्यवशिष्टं। तर्हि तत्र इत्यवस्थायां तत्र पूर्वं यत् सूत्रम् अस्माभिः पठितं वर्तते, किम्? उपसर्गाच्च इत्यनेन सूत्रेण अच् इति प्रत्ययः खलु। नासिका अच्, अपि च नासिकायाः नस् केन सूत्रेण? यत् सूत्रम् अधुना पठ्यमानं वर्तते, केन? उपसर्गात् बहुलम् इत्यनेन सूत्रेण नासिका शब्दस्य स्थाने नस् इति आदेशः। अतः प्रनस् इति नैव उपसर्गात् बहुलम् इति तु णत्वविधानं क्षन्तव्यः। नस् इति आदेशः अपि एतेनैव, केन? उपसर्गाच्च इत्यनेनैव अच तेनैव च नस् इति आदेशः। यथा अस्माभिः उन्नसः इत्यादिषु पठितं तथा। अतः प्रकृते उपसर्गादनोत्परः इत्यनेन सूत्रेण णत्वं क्रियते। वस्तुतः उपसर्गाद् बहुलम् इति वक्तव्यम्। उपसर्गाद् बहुलम् इत्यनेन णत्वं क्रियते। अतः प्रणसः इति प्रयोगः सिद्ध्यति इत्यर्थः। एवं किल। एवञ्च वस्तुतः प्रणसः इति उपसर्गाच्च इत्यस्य उदाहरणं भवति अच विधान संदर्भे, नस् इति आदेश संदर्भे च। उपसर्गादनोत्परः इत्यत्र निर्मितस्य उपसर्गाद् बहुलम् इत्यस्य सूत्रस्य उदाहरणं तु भवति तत्र
णत्वविधानाय कः किमुदाहरणं प्रणसः अन्यानि चापि उदाहरणानि अस्माभिः दृष्टानि यानि उदाहरणानि व्याख्यात्रा अस्माकं कृते भाष्यादिग्रन्थाद् आनीय प्रकृते दर्शितानि समीचीनम् एवञ्च एतावान् विशेषः अत्र सूत्रे पठितः णत्वविषयकः इदानीं वयम् अग्रे गच्छामः अग्रे उच्यते किमुच्यते वेरिति वार्तिकम् उच्यते वार्तिकम् एवं वर्तते किम् वेर्ग्रो वक्तव्यः इत्यस्ति तत्र वेः इत्यस्ति पंचमी विभक्तेः एकवचनम् ग्रह इति वर्तते विधीयमानं प्रथमान्तं वक्तव्यः इति प्रथमान्तं पदं वचनम् एवं नाम एवं रीत्या वचनं कर्तव्यम् इत्यर्थः वार्तिकस्य अर्थः द्रष्टव्यः किं कथयति अर्थं व्याख्यायां वेः परः यः नासिका शब्दः नाम वि इत्यस्मात् उपसर्गात् परः यः नासिका शब्दः वर्तते सः ग्रादेशं प्राप्नोति उपसर्गाच्च इत्यनेन तु नसि इति आदेशः क्रियते स्म सत्यम् परन्तु प्रकृते वे इति उपसर्गात् परः यदि नासिका शब्दः भवति तर्हि तस्य स्थाने तु ग्र इति आदेशः कर्तव्यः कस्य स्थाने नासिका इति शब्दस्य स्थाने इत्यर्थः उदाह्रियते किम् विग्रह विग्रहः विग्रह इति विग्रहः इति न विग्रह तर्हि विग्रह इति उदाहरणे कथं विग्रहः कर्तव्यः इति चेत् विगता नासिका यस्य इति विग्रहः विग्रहयोः भेदः वर्तते विग्रह तत्र यस्य नासिका एव विगता वर्तते विग्रहस्तु अस्माभिः द्विविधः पठितः लौकिकविग्रह अलौकिकविग्रहः सः विषयः भिन्नः प्रकृते तु अस्माभिः विग्रह इति प्रयोगः साध्यमानः वर्तते समीचीनं तर्हि विगता नासिका यस्य इति लौकिकविग्रहः समासः अपि च उत्तरपदलोपः केन प्रादिभ्यो धातुजस्य वाच्यो वाचोत्तरपदलोपः प्रकृते वि इति प्रादिरेव अतः गता इत्यस्य लोपः भवति विनासिका इति अवशिष्यते कथयति अग्रे किं कथयति प्रकृतवार्तिकेन नासिका शब्दस्य ग्रादेश इति बहवः नाम वेर्ग्रो वक्तव्यः इत्यनेन वार्तिकेन नासिका शब्दस्य स्थाने ग्र इति आदेशो भवति इत्यर्थः एवं खलु अतः विग्रहः इति प्रयोगः क्षन्तव्यः पुनः अहम् अशुद्धं वदनस्मि विग्रह इति प्रयोगः सिद्धः भवति रामः इति एवत् अकारान्तः एव अयम् अपि शब्दः अतः विग्रह विग्रौ विग्रहाः एवं रूपाणि भवन्ति समीचीनम् एतावान् विचारः एतद् वार्तिकगतः वर्तते तत्र इतोपि एकम् अन्यद् वार्तिकं वर्तते यच्च व्याख्यात्रा न व्याख्यातं परन्तु अस्माभिः तत्र तस्य वार्तिकस्य व्याख्यानं कर्तव्यम् अस्ति तद्वार्तिकं पठनीयं वर्तते वार्तिकं वर्तते ख्यश्च इति कः अर्थः वार्तिकस्य अर्थः सरलः किम् नाम वेः परः यः नासिका शब्दः अस्य अर्थः अस्माभिः स्वयं कर्तव्यं प्रकृते प्रकरणं दृष्ट्वा वेः परः यः नासिका शब्दः सः ख्यादेशं प्राप्नोति इत्यर्थः ख्य इति आदेशं प्राप्नोति अकारान्तः ख्य इति आदेशः गतवार्तिकेन तु अकारान्तः ग्र इति आदेशः विहितः प्रकृतवार्तिकेन अकारान्तः ख्य इति आदेशः विधीयते इत्यर्थः समीचीनं तर्हि उदाहरणं किं दत्तं विख्यः इति एवं खलु तर्हि प्रकृते अपि विग्रहप्रकारः अत्रापि समानः एव नास्ति भेदः कः विग्रहः कर्तव्यः इति चेत् तदेव विगता नासिका यस्य सः
विख्यः। अतः प्रकृतेपि समासविधानं प्रातिपदिकसंज्ञा सुप्लुक् इत्यादिकं सर्वं पूर्ववत्। यदा विनासिका इति स्थितिः लभ्यते इति स्थितौ भवामः, तदा एतेन वार्तिकेन नासिका शब्दस्य स्थाने ख्य इति आदेशः क्रियते। अतः विख्यः इत्यपि प्रयोगो भवति इत्यर्थः। एवं किल? अतः अयं विशेषः अस्य वार्तिकस्य विषये वर्तते। अग्रे विचारः पठनीयः वर्तते। वेर्ग्रो विख्यः तदेव विग्रहादिकं यथा पूर्वमेव भविष्यति इत्यस्ति। अस्तु, अग्रिमं विचारं प्रविशामः। अत्र कश्चन विचारः इतोपि क्रियमाणः वर्तते ग्रन्थकारेण। किमुच्यते इति चेत् पश्यन्तु। आदौ व्याख्यानं तस्य अग्रिमस्य विचारस्य अवतरणिकां कथयन्नस्ति। कः व्याख्याता? किं कथयति? विगता नासिका यस्य इति विग्रहे अचि नसादेशं टापि च विनसा इति भट्टिप्रयोगः न युज्यते। एवं खलु? कविः एकः भट्टिः। भट्टिकाव्यम् इति कृत्वा तस्य काव्यमपि प्रसिद्धं वर्तते। पाणिनेः सूत्राणि आदाय सूत्रक्रमम् आदाय तेन समग्रं काव्यमेव लिखितं वर्तते। प्रसिद्धं तद् काव्यं विद्वत्सु तदीयस्य काव्यस्य महती प्रतिष्ठा च वर्तते। तेन स्वीये काव्ये प्रयोगः कृतः वर्तते। कः? विनसा इति प्रयोगः कृतः वर्तते। वक्ष्यति, मूले स्वयमपि वक्ष्यति ग्रन्थकारः। वस्तुतः सर्वेणापि वैयाकरणेन भट्टिकाव्यम् एकवारम् अवश्यं पठनीयम्। भट्टिकाव्ये विद्यमानाः ये श्लोकाः सन्ति, रुचिकर्या कथया उपनिबद्धाः वर्तन्ते, ते श्लोकाः पाणिनेः सूत्रस्य क्रमम् आश्रित्य निर्मिताः वर्तन्ते। नाम पाणिनेः सूत्राणि यथा यथा वर्तन्ते, वृद्धिराद्यैचित्यतः आरभ्य अ इति सूत्रं यावत्, तेषां सूत्राणां यानि उदाहरणानि सम्भवन्ति, तानि उदाहरणानि सूत्रक्रममादाय काव्यं लिखितं वर्तते। अन्यदपि एकं काव्यं वर्तते अर्जुनरावरणीयम् इति। तस्य महाकाव्यस्यापि तत्र एवमेव वैशिष्ट्यं वर्तते। तदपि भूमभट्टः कश्चन काश्मीरदेशीयः विद्वान् कविः, तेन पाणिनेः सूत्रक्रममादाय तद्महाकाव्यं लिखितं वर्तते। भवतु नाम। तर्हि तदीय महाकाव्ये प्रयोगः लभ्यते विनसा। तन्न सिद्ध्यति खलु? तत्र नासिका इति शब्दस्य स्थाने तत्र ग्रह इति आदेशः वक्तव्यः वा अथवा ख्य इति आदेशः वा वक्तव्यः। अतः रूपद्वयमेव भवति। वि उपसर्गात् परः यदि नासिका शब्दः अस्माभिः इष्टः तर्हि रूपद्वयमेव भवति। किं? विग्रह, विख्यः इति। एवं खलु? तर्हि रूपद्वयमेव भवति इति कृत्वा कथं तत्र विनसा इति वि उपसर्गात् परे नसि इति आदेशः श्रूयते? पुनः अच प्रत्ययोऽपि कृतः वर्तते। पुनः तस्मात् टापि सति विनसा इति प्रयोगः कृतः वर्तते। तत्तु न युज्येत खलु? अतः अग्रे कथयति ग्रादेशस्य अस्य नसादेशं प्रति अपवादत्वादित्याक्षिपति। नाम ग्रादेशः नसादेशस्य अपवादः वर्तते। नसादेशश्च केन? उपसर्गाच्च इत्यस्य। नाम नसादेशस्य ग्रादेशः केन विधीयते? वेर्ग्रो वक्तव्यः। अयं ग्रादेशः अपवादः। एवमेव ख्यादेशोऽपि अपवाद एव। एवं खलु? ख्यादेशस्तु ग्रादेशस्य अपवादः न। कुतः? यतः तत्र ख्यश्च इति च इत्यनेन
ग्रह अपि ग्राह्यः नाम ग्रह इति आदेशोऽपि भवति अतः रूपद्वयमपि स्वीकर्तव्यम् विग्रह इत्यपि विख्यः इत्यपि अतः अपवादः तत्र ग्रादेशः प्रवर्तते खलु अतः कथं विनसा इति प्रयोगः कृतः तदेव आक्षिपति मूले ग्रन्थकारः किं कथयति कथं तर्हि विनसा हतबान्धवा इति भट्टिः एवं किल स्त्रीलिङ्गे कथं तेन विनसा इति प्रयोगः कृतः विग्रा इति कर्तव्यम् इति वक्तव्यम् अथवा विख्या इति वा वक्तव्यम् यद्यपि सत्यं विग्रा इत्युच्चारिते विनसा विख्या इति वा उच्चारिते तत्र छन्दोभङ्गः स्यात् तस्य परन्तु तेन प्रकारान्तरेण छन्दः तत्र छन्दसु वर्णाः छन्दसु वर्णाः प्रकारान्तरेण तथा निवेशनीयाः यथा प्रयोगसाधुत्वमपि रक्षितं स्यात् तव काव्यमपि निर्मितं स्यात् तथापि तेन विनसा इत्येव प्रयोगः कृतः तत् कथं सम्भवति इति तत्र कथयति समाधानं कथयति समाधत्ते नाम प्रयोगसमर्थनं प्रकारान्तरेण करोति किं विगतयेति पठन्तु मूले किमुक्तं विगतया नासिकया उपलक्षिता इति व्याख्येयम् इत्यर्थः विगतया नासिकया उपलक्षिता एवं रीत्या व्याख्यानं कृत्वा तत्र समाधानं कर्तव्यम् एतां पङ्क्तिम् इतोपि स्पष्टीकुर्वन् कथयति व्याख्याता किं कथयति पश्यन्तु विगता नासिका विनाशिका एवं किल प्रादिसमासः तत्र प्रादिसमासः वर्तते बहुव्रीहिः नास्ति एवं खलु एतत्तु सर्वमपि किम् उपसर्गाच्च नाम नसादेशः यः उक्तः उपसर्गाच्च अपि च वेर्ग्रो वक्तव्यः इति च यदुक्तम् एवं खलु अयं च विषयः अपि च ख्यश्च इति यः विषयः एते सर्वेपि विषयाः बहुव्रीहिसमासस्थाः एवं खलु एते सर्वेपि बहुव्रीहिसमासे एव इमानि विधानानि भवन्ति परन्तु तत्र आदौ किं क्रियते नाम विनसा इति प्रयोगसाधनाय आदौ किं क्रियते विगता नासिका विनाशिका इति आदौ तत्र प्रादिसमासः क्रियते स च तत्पुरुषः एवं किल विगता नासिका विनाशिका आदौ प्रादिसमासः क्रियते प्रादिसमाससन्दर्भे तु विनाशिका इति प्रयोगः साधयितुं शक्यते क्लेशो नास्ति यतः नसादेशविधानम् अथवा ग्रादेशविधानम् अथवा ख्यादेशविधानम् इत्यादीनि विधानानि तु बहुव्रीहावेव उक्तानि वर्तन्ते तत्पुरुषेणोक्तानि सन्ति एवं किल अतः आदौ तत्पुरुषे प्रादिसमासं विधाय प्रादिभ्यो तत्र प्रादयः गताद्यर्थे प्रथमया इत्यादि वार्तिकेन तत्र प्रादिसमासः आदौ कर्तव्यः विनाशिका इति निर्मातव्यम् तत्र कथयति अबहुव्रीहित्वान्न ग्रादेशः प्रकृते विनाशिका इत्यत्र बहुव्रीहिसमास एव नास्ति इति कृत्वा ग्रादेशोऽपि न भवति एवं खलु तत्र कथयति किन्तु टायां नाम टा इति प्रत्ययः यदा क्रियते टा नाम टा तत्र टाप् इति नाम स्त्रीलिङ्गप्रत्ययः यदा क्रियते तदा पद्दन्नो मासन्नोषन् यकञ्चकन्नुदन्नासञ्छस्प्रवृतिषु इति नसादेशे तेन सूत्रेण नस इति आदेशः कर्तव्यः विनसा इति तृतीयान्तं रूपम् एवं खलु परन्तु टायाम् इति टापन एकक्षणं हरिः ओम् टापन तत्र तृतीयान्तः प्रयोगः उच्यमानः वर्तते कः टापन परन्तु तत्र टा इति नाम टाभ्यां भिस् इति टा इति प्रत्ययः गृहीतः वर्तते टायाम् इति तर्हि विगता नासिका विनाशिका इति आदौ साधितं खलु बहुव्रीहि समासः तत्र नास्ति तर्हि ग्रादेशः न भवति सत्यं किन्तु इत्यतः पुनः चिन्तनीयं किं कथयति किन्तु टायां नाम टा प्रत्यये परतः सत्यं शसादिषु परतः एव खलु पदादयः आदेशाः भवन्ति इति अस्माभिः शब्दाधिकारप्रकरणे विस्तरेण पठितम् अस्ति किन्तु टायां पद्दन्नो मास् इत्यनेन नसादेशः नाम टा प्रत्ययः यदा परे भवति तदा नसादेशः क्रियते का स्थितिः आयाता तर्हि वि नस् टा इति प्रत्ययस्य
आ इति अवशिष्यते विनसा यथा तत्र पदशब्दस्य पदा इत्यादीनि रूपाणि तत्र साध्यन्ते स्म अस्माभिः। अतः प्रकृते तृतीयान्तः एषः प्रयोगः इति विनसा इति तृतीयान्तं रूपं साध्यते इति कः किं रूपं विनसा हतबान्धवा इति। तर्हि तृतीयान्तं यद् रूपं वर्तते तद् अग्रे कथयति उपलक्षिता इत्यध्याहार्यम् इति भावः इति। विगतया नासिकया उपलक्षिता इति व्याख्येयम्। नाम प्रकृते उपलक्षिता इति अध्याहारं कृत्वा तत्र श्लोकस्य संगतिः कर्तव्या। नाम विनसा नाम विगता नासिका यस्याः वर्तते तया उपलक्षिता हतबान्धवाः। इदानीं तत्र हतबान्धवा तत्र इदानीं भट्टिकाव्यम् उद्घाट्य द्रष्टव्यं तत्र। नाम हतबान्धवाः इति तत्र श्लोकस्य मध्ये क्वचित् प्रयोगः कृतः वर्तते वा? नाम हतबान्धवाः इति तत्र पुल्लिङ्गे प्रयोगः कृतः वर्तते वा अथवा हतबान्धवा इति हताः बान्धवाः यस्याः सा हतबान्धवा इति स्त्रीलिङ्गस्य सः प्रयोगः अस्ति वा अथवा हताः बान्धवाः येषां ते हतबान्धवाः इति पुल्लिङ्गस्य प्रयोगः अस्ति वा इति तदर्थं भट्टिकाव्यं दृष्ट्वा तत्र द्रष्टव्यम्। अस्तु वयं कथञ्चित् यदि पुल्लिङ्गे अपि हतबान्धवाः इति अत्र स्वीक्रियमाणं वर्तते तर्हि अत्र विनसा इति तत्र विनसा इति तृतीयान्तं प्रयोगं स्वीकृत्य तत्र उपलक्षिता इति अध्याहारः कर्तव्यः। नाम मध्ये उपलक्षिताः इति पदस्य अध्याहारं कृत्वा तत्र पदस्य तत्र पद्यस्य संगतिः कर्तव्या, पद्यस्य अर्थश्च ज्ञातव्यः। नाम विनसा तृतीयान्तमिदं पदं नाम यस्याः नासिका विगता वर्तते तया इत्यर्थः। तृतीयान्तं पदं विनसा उपलक्षिता हतबान्धवाः एवं रीत्या तत्र संगतिः कर्तव्या इत्यर्थः। अतः प्रकारान्तरेण अर्थभेदेन समासान्तरं च आश्रित्य भट्टेः प्रयोगः अत्र साधितः वर्तते ग्रन्थकारेण विगतया नासिकया उपलक्षितेति व्याख्येयम् इति। नाम एवं रीत्या तत्र व्याख्यानं कर्तव्यम् इत्यर्थः। तत्र भट्टिकाव्यविषये ग्रन्थान्तरे किमपि उक्तम् अस्ति वा एकवारं पश्यामि। विगतया नासिकया उपलक्षिता तत्र भट्टिकाव्ये एतद् हतबान्धवा इति स्त्रीलिङ्गस्य एव प्रयोगः वर्तते। पुल्लिङ्गस्य बहुवचनान्तं तन्नास्ति, स्त्रीलिङ्गस्य एव एकवचनत्वं तत्र वर्तते। शूर्पणखायाः प्रसङ्गः वर्तते। सा शूर्पणखा या वर्तते सा विनसा वर्तते। सा किं वर्तते विग्रा वर्तते। वस्तुतः विग्रा इत्येव वक्तव्यं। विगता नासिका यस्याः सा विग्रा इत्येव। परन्तु विनसा तत्र विनासिका इति शब्दस्य नस् इति आदेशे सति तृतीया विभक्तेः एकवचने विनसा इति प्रयोगः भवति। अपि च तद् सा व्यवस्था विकल्पेन अस्ति खलु इति वयं स्मरामः सम्यक्तया। अतः एव तत्र पादः पादौ पादाः इत्येवमपि रूपाणि भवन्ति। पादः पादौ पादाः अपि च पदः पदा पद्भ्याम् इत्यादीनि रूपाणि अपि भवन्ति। तत्सर्वं स्मर्तव्यम् अस्माभिः, अन्यथा अत्र तेः विचारः बुद्धौ न प्रविशति। अतः विनासिका इत्यपि प्रयोगः भवितुम् अर्हति तत्पुरुषे। नाम पद्दन्नोमास् इत्यनेन यत्र नसादेशो न भवति तत्र विनासिका इत्यपि प्रयोगः। विनासिका इति चेत् तर्हि तु तृतीया विभक्तेः एकवचने कः प्रयोगः भविष्यति? विनासिकया इति प्रयोगः भविष्यति। परन्तु प्रकृते नसादेशपक्षे विनसा इत्येव प्रयोगः भवति इति प्रयोगः भवति। अतः विनसा उपलक्षिता या हतबान्धवा शूर्पणखा वर्तते एवं रीत्या सूत्रार्थः तत्र एवं रीत्या तत्र प्रयोगसमर्थनं कर्तव्यम्।
नाम विनसा नाम विकृतया नासिकया उपलक्ष्यते या, विकृतया नासिकया ज्ञायते या का सा शूर्पणखा इत्यर्थः। सा च हतबान्धवा वर्तते, नाम हताः सन्ति यस्याः बान्धवाः इति भट्टिकाव्यस्य प्रयोगः युक्त्या तत्र ग्रन्थकारेण साधितः वर्तते। एवञ्च नाम एतादृश प्रदर्शनेन अथवा एतादृश विवरण पठनेन अस्माकमपि तत्र प्रयोगपाटवं लभ्यते, अपि च काव्यानाम् अध्ययनाय किञ्चन सामर्थ्यम् अन्तः उत्पद्यते इत्यर्थः। एवं किल? तर्हि एतावान् विशेषः अस्मिन् सूत्रे वर्तते। उपसर्गाच्च इति सूत्रे आहत्य एतावान् विशेषः एतावता अस्माभिः पठितः। णत्वप्रसङ्गस्तु प्रकृते नास्ति। समीचीनम्। अतः भट्टिप्रयोगः युक्त्या अत्र साधितः भवतु। तर्हि एतावन्तं विचारं कृत्वा इदानीं वयम् अग्रिमं सूत्रं स्मः प्रविशन्तः। अग्रिमं सूत्रं भवति इत्थम्। कथमिति चेत् सुप्रात सुष्व सुदिवशारि कुक्षचतुरश्रैणि पदाजपदप्रोष्ठपदाः इति सूत्रे एकमेव पदम् अस्ति। तत्र प्रथमा विभक्तिः बहुवचनं च भवति। कथं विग्रहः? इतरेतरे योगद्वन्द्वः भवति, परन्तु कथं विग्रहः इति चेत् सुप्रातश्च सुष्वश्च सुदिवश्च शारिकुक्षश्च चतुरस्रश्च एणिपदश्च अजपदश्च प्रोष्ठपदश्च। सुप्रात सुष्व सुदिवशारि कुक्षचतुरश्रैणि पदाजपद प्रोष्ठपदाः। पुनः वदामि। सुप्रात सुष्व सुदिवशारि कुक्षचतुरस्र एणिपद चतुरस्रैणि पदाजपदा एणिपदाजपद प्रोष्ठपदाः। नाम तत्र पृथक् पृथक् पदानि यानि सन्ति तेषामेव मिथः सम्बन्धः ज्ञातव्यः। अस्तु, समस्तपदानि एव इमानि सन्ति। किं कथयति सूत्रं? कः अभिप्रायः इति चेत् पश्यन्तु व्याख्यानम्। अच् प्रत्ययः अस्तु, व्याख्याने साक्षात् उदाहरणचर्चा एव आरब्धा वर्तते। सूत्रार्थं मूले पश्यन्तु किम् उक्तवान्। एते नाम के? सुप्रातादयः। कति सन्ति एते? सुप्रात सुष्व सुदिव शारिकुक्ष चतुरस्र एणिपद अजपद प्रोष्ठपद अष्टौ सन्ति आहत्य। तर्हि एते ये सुप्रातादयः सन्ति अष्ट अथवा अष्टौ, एते बहुव्रीहयः अच प्रत्ययान्ताः निपात्यन्ते। नाम प्रकृते बहुव्रीहि समासः भवति। नाम प्रकृते बहुव्रीहि समासः, क्वचित् बहुव्रीहि समासो न सम्भवति। यत्र बहुव्रीहि समासः सम्भवति तत्र अच् इति प्रत्ययो न सम्भवति। अतः एषु शब्देषु क्वचित् बहुव्रीहि समासस्य अप्राप्तेः अचिति समासान्तस्य च अप्राप्तेः इमे शब्दाः निपात्यमानाः वर्तन्ते। एवं किल? तर्हि कस्मिन् कस्मिन् शब्दे कः कः तत्र विधिः निपातितः वर्तते? नाम बहुव्रीहि निपातितो वर्तते वा, अचिति समासान्तः निपातितो वर्तते वा, अथवा उभयोरपि तत्र निपातनं कृतं वर्तते वा इति एतेषां शब्दानां तत्र विवरणपूर्वकम् अस्माभिः इदानीम् अग्रे ज्ञास्यते। तर्हि तत्र प्रथमः शब्दः कः इति चेत् सुप्रात इति। सुप्रात इति प्रथमः शब्दः वर्तते। कथयति अग्रे व्याख्याता कथयति किम्? अच् प्रत्ययः। कथं तत्र विग्रहः कथं कर्तव्यः इति चेत् शोभनं प्रातः यस्य अथवा शोभनं प्रातः अस्य सः सुप्रातः इति। तर्हि पश्यन्तु, अयं तु लौकिकविग्रहः। अलौकिकविग्रहः कथं कर्तव्यः? सुप्रातर् तावदेव।
इत्यवस्था यतः शोभनार्थे तत्र सु इति अव्ययं प्रयुज्यते, प्रातर् इति तु रेफान्तम् अव्ययम् अस्ति एव, अतः तत्र बहुव्रीहि समासः वक्तव्यः। बहुव्रीहि समासस्तु अनेकमन्यपदार्थ इत्यनेन भवितुम् अर्हति, परन्तु समासान्तः न सम्भवति। इतः पूर्वं समासान्तप्रत्यय अचिति समासान्तप्रत्यय विधायकानि यानि सूत्राणि अस्माभिः पठितानि, तेषु प्रकृते समासान्तः न सम्भवति। अतः एतेन सूत्रेण समासान्तः अच् प्रत्ययः निपात्यते। अतः का स्थितिः जायते? सुप्रातर्, प्रातः इत्यत्र रेफान्तः शब्दः भवति। सुप्रातर् अ इत्यवस्थायां कथयति अग्रे व्याख्याता, किं कथयति? अव्ययानां भमात्रेटि लोपः। अव्ययानां भमात्रेटि लोपः इत्येतद्वार्तिकं वयं तद्धितेषु पठिष्यामः, परन्तु तस्य सामान्येन अर्थः अत्र चिन्त्यते। नाम अव्ययानि यानि भवन्ति तानि भसंज्ञां यथा प्राप्नोति, भसंज्ञायां सत्यामेव तेषाम् अव्ययानां टिलोपः भवति। अतः तेन वार्तिकेन सुप्रातर् अ इत्यवस्थायां सुप्रातर् इत्यत्र विद्यमानः यः टिभागः अर् इति, तस्य टिभागस्य लोपः भवति। अतः सुप्रात् अ सुप्रात, सु सस्यऋत्वविसर्गे सुप्रातः इति सिद्ध्यति। कुतः? यतः अचिपरतः सुप्रातरि इत्यस्य भसंज्ञा भवति, अतः तत् सिद्ध्यति इत्यर्थः। एवं किल? अन्येषां शब्दानां विषये वयम् अग्रिमपाठे पठिष्यामः। अद्य तावत् अस्माकम् अस्य पाठस्य अत्रैव उपसंहारः क्रियते। मङ्गलम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।